कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम्। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। श्री गुरुभ्यो नमः। वन्दे संस्कृतमातरं। सर्वेभ्यः नमस्काराः। श्री रघुवीरगद्यं जयत्याश्रितसन्त्रासध्वान्तविध्वंसनोदयः प्रभावान् सीतया देव्या परमव्योमभास्करः। जय जय महावीर महाधीर धौरेय देवासुरसमर समय समुदित निखिल निर्जर निर्धारित निरवधिक माहात्म्य दशवदन दमित दैवत परिषदप्यर्थित दाशरथि भाव दिनकर कुल कमल दिवाकर दिविशदधिपति रण सहचरण चतुर दशरथ चरम ऋण विमोचन कोसल सुता कुमार भाव कंचुकित कारणाकार कौमार केलि गोपायित कौशिकाध्वर रणाध्वर धुर्य भव्य दिव्यास्त्र वृंद वंदित प्रणत जन विमत विमथन दुर्ललित दोर्ललित तनुतर विशिख विताडन विघटित विशरारु शरारु ताटका ताटकेय जड किरण शकल धर जटिल नटपति मकुट तट नटन पटु विबुध सरिदति बहुल मधुगलन ललित पद नलिन रज उपमृदित निज वृजिन जहदुपल तनु रुचिर परम मुनिवर युवति नुत कुशिक सुत कथित विदित नव विविध कथा मैथिल नगर सुलोचनालोचन चकोर चंद्र खंड परशु कोदंड प्रकांड खंडन शौंड भुजदंड चंडकर किरण मंडल बोधित पुंडरीक वन रुचि लुंटाकलोचन मोचित जनक हृदय शंकातंक परिहृत निखिल नरपति वरण जनक दुहितृकुच तट विहरण समुचित करतल शतकोटि शतगुण कठिन परशुधर मुनिवर करधृत दुरवन मतम निज धनुराकर्षण प्रकाशित पारमेष्ठ्य क्रतुहर शिखरि कंदुक विहृत्युन्मुख जगदरुन्तुद जित हरिदन्ति दंत दन्तुरोरोन्त दशवदन दमन कुशल दशशत भुज मुख नृपति कुल रुधिर झर भर भरित पृथुतर तटाक तर्पित पितृक भृगुपति सुगति विहति कर नत परुडिषु परिघ अनृत भयमुषित हृदय पितृवचन पालन प्रतिज्ञावज्ञात यौवराज्य निषाद राज सौहृद सूचित सौशील्य सागर भरद्वाज शासन परिगृहीत विचित्र चित्रकूट गिरि कटक तट रम्यावसथ अनन्य शासनीय प्रणत भरत मकुट तट सुघटित पादुकाग्र्याभिषेक निर्वर्तित सर्वलोक योगक्षेम पिशित रुचि विहित दुरित वल मथन तनय बलिभुगनुगति सरभस शयन तृण शकल परिपतन भयचकित सकल सुर मुनिवर बहुमत महास्त्र सामर्थ्य द्रुहिण हर वल मथन दुरालक्ष्य शरलक्ष्य दंडकात पोवन जंगम पारिजात विराध हरिण शार्दूल
विलुलित बहुफलमखकलम रजनिचर मृग मृगयारंभ संभृत चीरभृदनुरोध त्रिशिरशिरस्त्रितयतिमिर निरास वासरकर दूषण जलनिधि शोषण तोषित ऋषिगण घोषित विजय घोषण खरतर खरतरु खंडन चंड पवन द्विसप्त रक्षसहस्र नलवन विलोलन महाकलभ असहाय शूर अनपाय साहस महित महामृध दर्शन मुदित मैथिली दृढ़तर परिरंभण विभव विरोपित विकट वीरव्रण मारीच माया मृग चर्म परिकर्मित निर्भर दर्भास्तरण विक्रम यशो लाभ विक्रीत जीवित गृध्र राज देह तिधक्षा लक्षित भक्त जन दाक्षिण्य। अत्र स्थगितम्। तद्दिने कार्यालये तांत्रिक दोषस्य कारणात् एवमेव अकस्मात् कार्यक्रमः स्थगितः। क्षमां याचे पुनरेकवारम्। अत्र खरतर खरतरु संस्कृत भाषायाम् अल्पप्राण महाप्राण ह्रस्व दीर्घ एते भाषायाः प्राणाः। खरतरु करः इत्युक्ते एषः हस्तः। खरः खरः इत्युक्ते गर्दभः अपि भवति। क्रूरः खरतर इत्यत्र क्रूरः अत्यन्त क्रूरः खर इति राक्षसः नाम राक्षसः इति। अतः पठनसमये अल्पप्राण महाप्राण ह्रस्व दीर्घ एतेषां किञ्चिदपि तद् 100% अत्र यदस्ति तथैव वक्तव्यम्। अतः पुनः पुनः पठनेन प्रति कक्षायाम् एतस्य पठनेन यदि दोषाः सम्भवन्ति उच्चारणे तत् पुनः अत एव मन्दं मन्दमेव वदामः। लाभ बहु तत्र सकृत् सकारस्य स्थले शकारः अनर्थः भवति। अतः तथा न कुर्मः। पुनः यथावत् अत्र महाप्राणः अस्ति चेत् तथैव पठामः। अत्र जटायुमोक्षविषये तद्दिने उक्तं। पुनरेकवारम् एतदुक्त्वा अग्रे गच्छामि। विक्रम यशोलाभ विक्रीत जीवित गृध्रराज। विक्रम यशोलाभ पराक्रमी सः पराक्रमस्य पराक्रम कीर्तेः आशया लाभेन विक्रीत जीवित स्वजीवनमेव सः पणीकृतवान्। विक्रीत इत्युक्ते he has staked अथवा he has sold. विक्रीत is literally sold, but he has not cared for his life. विक्रम यशो लाभ किमर्थं? विक्रम पराक्रमेण यः यशः प्राप्यते तस्य लाभेच्छया विक्रीत जीवित स्वस्य प्राणानेव पणीकृतवान्। तादृशः गृध्रराजः जटायोः देहदिदक्षा देहस्य तस्य केवलं रामदर्शनकाङ्क्षया सः तत्र भूमौ पतितः आसीत्। तत्र पक्षौ रावणस्य खड्गेन छिन्नौ जातौ। दिधक्षा दग्धुम् इच्छया इत्युक्ते अन्तिमसंस्कारः। लक्षिता इत्युक्ते तस्य दर्शनेन भक्तजनदाक्षिण्य रामः किं कृतवान्? एषः गृध्रः एतस्य अन्त्यसंस्कारम् अहं कथं करोमि तथा किमपि चिन्तनं न कृतवान्। एषः उपकारं कृतवान् अस्ति। मदर्थे सीतायाः अपहरणं किञ्चिद्वा निरुध्य रावणम् अभिमुखः भूत्वा अत्यन्तपराक्रमेण स्वप्राणान् पणीकृत्य एषः इदानीं प्राणं त्यक्तवान् अस्ति। अतः अस्य अन्तिमसंस्कारः मम कर्तव्यम् इति चिन्तयित्वा रामः दिधक्षा लक्षिता इत्युक्ते तस्य दाह प्रायः अग्नि संस्कारं कृत्वा भक्तजनदाक्षिण्य भक्तानां विषये सौशील्यगुणं यः प्रदर्शितवान् राम जय जय।
अस्तु, अग्रिमचूर्णिकां पश्यामः। एतद् एवम् अस्ति, रामायणस्य कथाः अहं पुनः पुनः वदामि एतत्, यतः वाल्मीकिरामायणे सहस्राधिकश्लोकेषु यदुक्तमस्ति तद् देशिकैः प्रायः चूर्णिकाद्वयं चूर्णिकात्रयं कदाचित् केवलम् एकस्यां चूर्णिकायां समस्तसुन्दरकाण्डस्य कथा अत्यन्तसंक्षिप्तरूपेण उक्तमस्ति। अतः किञ्चिद्वा वाल्मीकिरामायणस्य कथाम् अत्र उक्त्वा अग्रे चूर्णिका विषये वदामि। कल्पित विबुध भाव कबन्धाभिनन्दित। अत्र कबन्ध मोक्ष विषये उक्तमस्ति। कल्पित इत्युक्ते सम्पादितः। विबुध भाव, विबुध अमरा निर्जरा देवा त्रिदशा विबुधा सुराः इति अमरकोशे। विबुधाः इत्युक्ते सुरः। एष कबन्धस्य कथां वदामि। कल्पित विबुध भाव इत्युक्ते सम्पादित पुनः सुरभाव, देवत्वं येन सम्पादितं तादृश कबन्धाभिनन्दिता। कबन्धेन, कबन्धो नाम राक्षसेन, अभिनन्दितः एषः स्तुतः। You are thanked by Kabandha who regained his original form. कबन्धः नाम पुरा धनुः नाम कश्चित् दानवः आसीत्। सः किं कृतवान्? उग्रेण तपसा पितामहं सर्वे तपसा ब्रह्माणं तोषयन्ति, ब्रह्मा वरं ददाति। एतत् वरशापयोः विषये एव अस्माकं तत्रापि रामायणे अत्र अरण्यकाण्डे पूर्वमपि खरदूषण त्रिशिरस् विषये ज्ञातवन्तः। एवमेव बहूनां ते शापग्रस्ताः। This curse and boon, that's a very actually fascinating thing, especially in Hindu mythology. तत् किमर्थं शापः, कदा वरं दीयते, एतत् सर्वं बहु तदेव महान् विषयः अस्ति। अस्तु, अत्र धनु नाम दानव, एषः दानवः, सः उग्रतपसा पितामहं तोषितवान्। पितामहः किं कृतवान्? एतस्य दीर्घमायुः भवतु इति वरं दत्तवान्। सामान्यतः किं कुर्वन्ति? प्राप्तवरः एषः, सर्वे राक्षसः वा भवतु, यदा वरं दीयते तस्य सामान्यतः दुरुपयोगः एव अधिकतया दृश्यते। एषः अपि प्राप्तदीर्घायुः अति गर्वितः इन्द्रेण सह योद्धुं स्वर्गम् अगच्छत्। तत्र तयोः मध्ये घोरं युद्धं सञ्जातं। शक्रः किं कृतवान्? वज्रायुधेन, तस्य महान् अत्यन्त तीक्ष्णम् आयुधम् अस्ति वज्रायुधं, तेन एतस्य शिरः शरीरमध्ये प्रावेशयत्। एतदासीत् खलु, एतत् शरीरमध्ये प्रावेशयत् वज्राघातेन, तथा अभवत्। किन्तु ब्रह्मणः वरः आसीत् इति कारणात् सः न मृतः। अनन्तरम् एवं तस्य विकृतशरीरः अभवत्, सः विकृतशरीरः अभवत्। आहारं विना अत्यन्तकष्टम् अनुभूयमानः एषः पुनः इन्द्रमेव प्रार्थयति। तदा प्रसन्नः इन्द्रः योजनमायतौ बाहु योजनम् इत्युक्ते 8 किलोमीटर्स्, तावान् दीर्घः बाहु, तीक्ष्णदंष्ट्रं तस्य भोजनं सर्वं खादितुं, वदनं वक्षसि दत्तवान्। तत्सर्वं बाहु अपि अभवत्, कबन्ध इति तस्य नाम अभवत्। अनन्तरं खादितुं तत्र केवलं मुखं, तत्र दंष्ट्रः, दट् प्रोट्रूडिङ्ग् टीत्, एतदपि अभवत्। तदा प्रभृति एषः वने विचरन् सुदीर्घबाहुभ्यां वन्यप्राणिनः एवं कदाचित् ऋषीनपि भक्षयन्ति स्म। एवमेव गच्छति काले रामः तत्र स्वसीता लक्ष्मणः तं प्रदेशम् आगतवान्। एषः
अनन्तरं एषः किं करोति स्वबाहुभ्यां रामलक्ष्मणौ सः एवं गृहीतवान्। तदा किं करोति रामः खड्गेन लक्ष्मणं वदति एक बाहुं त्वं छेदनं करो अन्यदेकम् अहं करोमि इति। तदा तस्य शापमोचनमपि अभवत्। सः पुनः तस्य विकृतरूपं विहाय दिव्यशरीरधरः स्वर्गलोकं गतवान् इति कथा अस्ति तत्र वाल्मीकिरामायणे। तादृशः कबन्धः कल्पित विबुध भाव कबन्धाभिनन्दिता। कबन्धस्य यदा शाप विमोचनम् अभवत् सः श्रीरामं स्तुत्वा स्वलोकं गतवान्। तादृश राम जय जय। अनन्तरं स एव एतस्य ऋष्यमुखपर्वतं वक्तुं यद्यपि सः इदानीं राक्षस रूपे आसीत् किन्तु सः उपकृतवान् रामस्य साहाय्यं सीतान्वेषणकार्ये रामस्य साहाय्यं कृतवान्। तत्र ऋष्यमुखपर्वतं किष्किन्धा इति प्रदेशं गन्तुं स एव सूचयति। तदनुगुणं रामः ततः प्रस्थितः भवति। अत्र अन्तिम अरण्यकाण्डे अन्तिमचूर्णिका अवन्ध्यमहिम मुनिजन भजन मुषित हृदय कलुष शबरी मोक्ष साक्षी भूत। अवन्ध्य महिमा मुनिजन भजन मुषित हृदय कलुष। पठन समये एवं कुर्वन्तु। अवन्ध्य महिमा मुनिजन भजन मुषित हृदय कलुष शबरी मोक्ष साक्षीभूत। अवन्ध्याः के वन्ध्य इत्युक्ते व्यर्थम् इति, फ्यूटैल् इति भवति खलु तथा। अवन्ध्य इत्युक्ते विच् नेवर् गोस् वेस्ट्। अवन्ध्य महिमा इत्युक्ते अनिष्फलाः महिमानः येषां ते मुनिजनाः। अवन्ध्य महिमा मुनिजना, this is an Avandhya Mahima is an adjective for Munijana whose blessings never go waste. They are never futile. They always yield good results. Tadrisha Avandhya Mahima Munijana Anishpala Mahima Yesham te Tadrisha Munijanaha Tesham Bhajana इत्युक्ते सेवया अथवा सत्कारेण मुषित हृदय कलुष। मुषित इत्युक्ते अपहृत इति अथवा दूरीकृत हृदय कलुष। हृदये यत् कालुष्यम् अस्ति अति पूज्यानां मुनिजनानां सेवया एतत् शबर्याः विशेषणं। शबरी कथम् आसीत् इत्युक्ते मुनिजनानां सेवां कृतवती। कीदृशानां मुनिजनां सेवा? अवन्ध्य महिमानः इत्युक्ते येषां सेवा कदाचित् निष्फलं न भवति। तादृश महिमावन्तः मुनिजनाः तेषां भजन सेवया मुषित हृदय कलुष। एतेषां सेवया मतङ्गाश्रमे एषा शबरी इति शबरकन्यका आसीत्। निषाद कुल तत्र तेषामेव कुलस्य एषा जटिला तत्र मतङ्गाश्रमे आसीत्। तत्र मतङ्गः शबरीम् उक्त्वा सः सशरीरं स्वर्गं गतवान्। शबरीम् उक्तवान् रामलक्ष्मणौ अत्र आगच्छतः तयोः सेवां कुरु अनन्तरमेव तव मोक्षः इति उक्तवान् आसीत्। अतः तं कालं प्रतीक्षन्ति शबरी। कीदृशी आसीत् सा? मुषित हृदय कलुष। तस्याः हृदयम् अत्यन्त निर्मलम् आसीत्। तत्र कालुष्यं किञ्चिदपि नासीत्। तादृशी शबरी शबर्याः मोक्ष साक्षीभूता। मोक्षस्य तस्याः लोकात् सा मुक्तवती, मोक्षं प्राप्तवती। रामः शबरी मोक्षस्य साक्षीभूतः जातः। केवलं
he was a witness for Shabari's salvation. You were the witness to the salvation of Shabari, who had served several saints of unblemished reputation, Avandhya Mahima, unblemished reputation with a very pure heart. एषा शबरी शबर्याः कथामपि सर्वे जानन्ति एव. तस्याः अत्र मतङ्गाश्रमे सा इदानीं वृद्धा जाता अस्ति. मतङ्गाश्रमे तपस्सिद्धानाम् अत्यंत प्रभाविणां मतङ्गशिष्याणां सेवया एषा परिशुद्धात्मा जाता. सा गुरोः वचनानुसारं रामदर्शनार्थं प्राणान् धृतवती. अत्र स रामः आगमिष्यति, रामलक्ष्मणौ आगमिष्यतः, तयोः सत्कारं कृत्वा अनन्तरमेव मम मोक्षः इति सा ज्ञातवती. अतः तयोः सत्कारं कृत्वा स्वस्याः जीर्णदेहं त्यक्त्वा स्वर्गं गतवती. अतः रामः अत्र केवलं Rama was a mere witness. So Shabari had already whatever a person had to have in life. She had served her master well and for long, and she had no worry, no grief, no fear about the future. And permitted by Rama, she gave up her mortal body and went to heaven. So Rama was a mere witness, and Shabari had a satisfaction. किमर्थं राम दर्शनं विना किं शबर्याः मोक्षः न भवति स्म वा? सर्वे रामस्य विषये बहु श्रुतवन्तः. रामस्य काले एव शबरी अपि आसीत्. अतः गुरोः वचनानुसारेण रामः कदा आगमिष्यति तदा एव मम मोक्षः भविष्यति इति तस्याः दृढनिश्चयः आसीत्. तयोः रामलक्ष्मणयोः सत्कारं कृत्वा अनन्तरं सा स्वर्गं गतवती. एतादृश दृश्यस्य साक्षीभूतः रामः अभवत्. तादृश राम जय जय. अत्र अरण्यकाण्डः समाप्यते. इदानीं किष्किन्धाकाण्डं प्रविशामः. रामायणे एकैककाण्डस्य नामकरणे अपि अत्यन्त औचित्यम् अस्ति. प्रथमं बालकाण्डः. तत्र श्रीरामस्य श्रीराम लक्ष्मण भरत शत्रुघ्नानां जन्म, तेषां बाल्यावस्थायां यद्यत् प्रवृत्तं तत्सर्वं तत्र विवृतम्. अनन्तरं अयोध्याकाण्डे रामस्य वनगमनं तदा एव आरप्स्यते. कथायाः अग्रिमभागः रामस्य वनगमनमेव प्रथम ग्रन्थि in the sense it's a turning point in the story. अनन्तरं अरण्यकाण्डे अरण्ये वासः, तन्मध्ये पुनरेकवारं द्वितीय ग्रन्थिः रावणेन सीतायाः अपहरणम्. एवं कथा अग्रे अग्रे सरति. इदानीं किष्किन्धा इति प्रदेशे प्रायः कथा घटनाः किष्किन्धा ऋष्यमुखपर्वते तत्रैव भवन्ति. अतः काण्डस्य नाम किष्किन्धाकाण्डः इति. प्रभञ्जनतनय भावुक भाषित रञ्जित हृदय. यत् प्रभञ्जनतनयः कः? प्रभञ्जन इत्युक्ते वायोः नाम. तस्य तनयः वायुसुतः. प्रभञ्जनतनय भावुक भाषित. वायुपुत्रस्य प्रभञ्जनतनयस्य वायुपुत्रस्य भावुक भाषित. भावुक इत्युक्ते अत्यन्त क्षेमङ्करः. तत् किञ्चित् वदामि तस्य विषये. अत्यन्त सुखावहः वचनानि, तेषां श्रवणेन वचनानां भाषित यत् कथितवान् हनुमान् तेन रञ्जित हृदय. यः अत्यन्त आनन्दित हृदय, आनन्दितं हृदयं यस्य सः. हे राम, वायुपुत्रस्य अत्यन्त करुणामृतसदृशवचनानि श्रुत्वा यः
सन्तोषम् अनुभूतवान्। तादृश राम जय जय। Your heart was gladdened by polite talk of Hanuman, the son of wind god. हनुमतः विषये किं वदामि तदि बहु अस्ति, केवलम् अत्यन्त संक्षिप्तरूपेण वदामि तस्य। अस्तु, कबन्धवचनानुगुणम् एते रामलक्ष्मणौ सः वदति, सुग्रीवः इति वानरराजः अस्ति, तस्य मैत्रीं सख्यं करोतु, सः सीतान्वेषणकार्ये साहाय्यं करोति, उपकरोति इति कबन्धेन सूचितं। तदनुगुणम् एते ऋष्यमूकपर्वत, तत्र पम्पातीरे विचरन्तौ ऋष्यमूकपर्वतं प्राप्तवन्तौ। पम्पातीरे पुनः तद् अत्यन्त रमणीयदृश्यमस्ति। तत्र तत्सर्वं दृष्ट्वा रामस्य मनसि पुनः सीता विषये अत्यन्त तत्सर्वं स्मृत्वा, यदि सीता अत्र भवति स्म, सीता यदि एतत् सर्वं रमणीयं दृश्यं द्रष्टुं मया सह सा भवति चेत् कथं भवति स्म इति पुनः सः दुःखतप्तः भवति। लक्ष्मणः तं सान्त्वयति। अनन्तरं तस्मिन् प्रदेशे एतौ रामलक्ष्मणौ द्विवचन पाठस्य अभ्यासं कर्तुं एतादृश रामलक्ष्मणयोः गमनं तत्सर्वं यतः रामलक्ष्मणौ धनुर्धरौ भ्रातरौ तेजस्विनौ एवं द्विवचनस्य बहुधा प्रयोगः, बहुधा किं सर्वत्र यदा यदा रामलक्ष्मणयोः विषये उच्यते तदा द्विवचनस्य प्रयोगः अत्यन्त भाषाभ्यासिनां तद् अत्यन्त उपकाराय भवति। एतौ धनुर्धरौ भ्रातरौ रामलक्ष्मणौ एवमेव विचरन्तौ पम्पातीरे आगतवन्तौ। तत्र सुग्रीवः नाम वानरराजः तत्रैव विचरन् आसीत्। सः मतङ्गाश्रमप्रदेशः, ऋष्यमूकपर्वतः, तत्र सः स्वस्य भ्रात्रा निष्कासितः, राज्यात् बहिः प्रेषितः सुग्रीवः तत्र सञ्चरन् आसीत्। तस्य भयं कीदृशम् आसीत् इत्युक्ते, यं कमपि अपरिचितं पश्यति चेत् वालिना, भ्रात्रा वालिना एव प्रेषितः, मम वधार्थं वालिना प्रेषितः इत्येव तस्य मनसि आसीत्। वालिः अत्यन्त पराक्रमी आसीत्। वालिः सुग्रीव एतौ भ्रातरौ। तद् विस्तारभयात् पुनः तत्सर्वं न वदामि, किन्तु सः मतङ्गाश्रमप्रदेशे किमर्थं वासं कृतवान् इत्युक्ते, वालिनः शापः आसीत्। सः दुन्दुभि इति राक्षसं मारितवान्, तस्य रक्तबिन्दवः मतङ्गाश्रमे बिन्दूनि पतितानि। अतः क्रुद्धः मतङ्गः तपोबलेन वालिः एव एतस्य वालिनः कार्यमेव इति ज्ञात्वा सः शप्तवान्, अत्र आगच्छति चेत् तव वधः भविष्यति इति। अतः यद्यपि राज्यात् बहिष्कृतः सुग्रीवः, केवलम् एतत् स्थलं क्षेमकरम् इति ज्ञात्वा तत्र अन्यैः कपिभिः वसति स्म। सः रामलक्ष्मणौ पश्यति, तस्य मनसि महान् अत्यन्त भीतिः उत्पन्ना जाता। सः पुनः कुत्रचित् तत्रैव समीप गुहायां किञ्चित् आत्मानं निगूहितं तत्र गच्छति। तदा हनुमान् अनन्तरम् अन्ये कपयः पश्यन्ति। हनुमान् कारणं पृच्छति। तदा यदा सुग्रीवः एवं भवति, हनुमान् वदति, न अत्र भयस्य कारणं न, तयोः दर्शनेन तादृशौ तौ इति न भाति। अतः अहं भिक्षुरूपेण तयोः समीपं गच्छामि, तौ किम् इच्छतः इति ज्ञात्वा अनन्तरम् आगच्छामि इति सः गच्छति। भिक्षुरूपेण इति वानररूपेण गच्छति चेत् प्रायः सः अत्यन्त बुद्धिमान्, बुद्धिर्बलं यशो धैर्यं निर्भयत्वम् अरोगिता अजाड्यं वाक्पटुत्वं च
हनूमत् स्मरणात् भवेत् इत्येव अस्ति। एकैक गुणे अपि हनुमान् अत्यन्त सः अपि यथा रामः गुणाकरः एषः हनुमान् अपि तथैव अस्ति। सः भिक्षुरूपेण आगच्छति, यतः अपरिचितौ तौ तयोः मनसि किम् अस्ति इति ज्ञात्वा अनन्तरं स्वरूपदर्शनं करोमि इति चिन्तयित्वा तयोः समीपम् आगच्छति। आगत्य किं करोति सः? अत्यन्तमधुरया वाचा प्रथमं तयोः प्रशंसां कृत्वा तयोः रामलक्ष्मणयोः रूप विक्रम तेजसां वर्णनं करोति। अनन्तरं युवयोः प्रभया एषः ऋष्यमुखपर्वतः एव पर्वतेन्द्रः अवभासितः, इत्युक्ते एषः पर्वतप्रदेशः भवतोः प्रभया अत्यन्त तेजः पूर्णः जातः इति प्रथमं वदति। प्रियवाक्येन कः न तुष्यति? अनन्तरं तयोः आगमनकारणं पृच्छति। अनन्तरं सः कः? आत्मनः परिचयं वदति। आत्मनः परिचयं कथं वदति? प्रथमं सुग्रीवस्य नाम, सुग्रीवो नाम धर्मात्मा कश्चित् वानरपुङ्गवः इति आरम्भं कृत्वा वीरो विनिकृतो भ्रात्रा जगद्भ्रमति दुःखितः प्राप्तोऽहं प्रेषितस्तेन सुग्रीवेण महात्मना राज्ञा वानरमुख्यानां हनुमान् नाम वानरः। अत्यन्त विनयेन स्वस्य परिचयं करोति। तस्य वचनं सर्वं श्रुत्वा कथं वक्तव्यम् इति भाष्यकारः पतञ्जलिः वदति। एकशब्दः सम्यक् ज्ञातः सुष्ठु प्रयुक्तः स्वर्गे लोके कामधुक् भवति। ये केवलम् एकशब्दं यत् वदामः तत् अत्यन्तं तस्य अर्थं सर्वं ज्ञात्वा सम्यक् सुष्ठु वदामः चेत् तेनैव अस्माकं स्वर्गलोकं गन्तुं तत् वीसा प्राप्यते इति सः वदति। हनुमतः वाक्कौशलम् अत्यन्तं करुणामृतम् आसीत्। सः वदति नानृग्वेद विनीतस्य न यजुर्वेदधारिणः न सामवेदविदुषः शक्यमेवं विभाषितुं नूनं व्याकरणं कृत्स्नम् अनेन बहुधा श्रुतं बहुव्याहरतानेन न किञ्चिदपशब्दितम्। एषः बहु उक्तवान् हनुमान्, तथापि एकशब्दमपि एतस्य अपशब्दः अनर्थकर वाक् तस्य मुखात् न निसृता। अनन्तरम् एतदपि वदति कथं वक्तव्यं, हिस् बाडी लैंग्वेज एंड ऑल, नो फाल्ट इज नोटिस्ड एनीवेयर इन हिस् फेस नॉर इवन इन हिस् आईज, हिस् वॉइस इज क्लियर, स्पीच इज अनएम्बिगुअस, दिस इज very much required. Hanumatah, the personality of Hanuman, for public speaking, I think it's a very good example. Many times we use so many unnecessary words like this one, that one, right, okay. Tat sarvam purana padani. Tat sambhashane ye chaturah bhavanti etat sarvam न उपयुज्य गंगा प्रवाहवत् भवति, अति वेगेन अपि न वदन्ति, अत्यन्त मन्दमपि न वदन्ति। अनन्तरं मुखे नेत्रयोः वा वदनस्य वा ओष्ठयोः विकारः न भवति। तथा अत्यन्त शान्तस्वरेण एषः उक्तवान्। रामस्य तु रामः अत्यन्त आकर्षितः, हनुमतः वाक्कौशलेन एव एषः आकर्षितः। तत्र चम्पूरामायणे भोजः तत्र अत्यन्त सुन्दर पद्यम् अस्ति तत्र, अतः वक्तुम् इच्छामि। तपन पवनयोर्यः प्राप्तवान् पुत्रभावं शतमख कृतपालि विद्यया जन्मना च स तु दशमुख कीर्तिस्तोम सोमस्य पक्षः चरम इव तनूमान् प्राप रामं हनुमान्। चरम इव तनूमान् प्राप रामं हनुमान्।
किमिति वर्णयति तपन पवनयोः यः प्राप्तवान् पुत्रभावं। तपनः इत्युक्ते सूर्यः। सूर्यः कथं हनुमतः पिता जातः? सः गुरुः। एषः बाल्ये किं कृतवान्? क्षुधार्तः फलमोहात् सूर्यमेव गृहीतुकामः। अनन्तरं किम् अभवत्? इन्द्रस्य वज्रायुधेन एतस्य हनुभङ्गः जातः। अनन्तरं सूर्यः एतस्मै व्याकरणम् अन्यशास्त्राणि सर्वं पाठयति। पिता यः गुरुः अपि यः पाठयति सः शास्त्रानुगुणं सः अपि पितृस्थानं प्राप्नोति। अनन्तरं पवनः एषः वायुपुत्रः एव। पवनयोर्यः प्राप्तवान् पुत्रभावं शतमखः इत्युक्ते इन्द्रः। शतं यज्ञान् कृतवान्, शतक्रतु इत्यपि तस्य नाम अस्ति। शतमख कृतपालि, पालि इत्युक्ते अत्र हनु। विद्यया जन्मना च एषः अत्यन्त कुशलः तादृशः स तु तादृशः हनुमान् दशमुख कीर्तिस्तोम सोमस्य पक्षचरमैव। अत्यन्त सुन्दर उपमा। दशमुखः कः? रावणः। रावणस्य कीर्तिस्तोम सोमः। कीर्तिस्तोम इत्युक्ते तस्य रावणस्य कीर्ति यशोमण्डलस्य, यशोमण्डलम् एव चन्द्रबिम्ब इव अस्ति, तस्य चरम पक्षचरमैव। चरमः पक्षः इत्युक्ते कृष्णपक्षः, शुक्लपक्षः कृष्णपक्षः इति अस्ति। प्रथमं शुक्लपक्षः, द्वितीयं कृष्णपक्षः। चरम इत्युक्ते लास्ट one in these two, it is कृष्णपक्ष। कृष्णपक्षे यथा कालक्रमेण चन्द्रस्य प्रकाशस्य क्षयः भवति तथा हनुमान् कथं रामस्य समीपं गतवान्? तनूमान्, वानर शरीरं विहाय भिक्षुरूपेण भिक्षु रूपं धृत्वा रामं प्राप। तत् कथम् आसीत् इत्युक्ते दशमुख कीर्तिस्तोमसोमस्य पक्षश्चरमैव। इदानीमेव हनुमतः गमनात् एव रावणस्य रावणस्य कीर्तेः क्षीणता तदारभ्य इदानीं हनुमतः रामस्य च मेलनं जातम्। एतेन अद्य आरभ्य, एतयोः मेलनदिनात् आरभ्य दशमुखस्य कीर्तिक्षयः आरब्धः इति। एतद् इट्स् वेरी symbolic that Ravana's fame started, the decline of Ravana's fame started with Hanuman meeting Rama. तथा अस्ति। प्रभञ्जनतनय भावुक भाषित। भावुक इत्युक्ते शिक्षा, व्याकरणं, छन्दः, वेद सर्वं सः सम्यक् पठितवान् आसीत्। अनन्तरम् एतेन अत्यन्त क्षेमङ्करः आसीत्। तस्य वचनानि क्षेमकरः इत्युक्ते इहलोके परलोके तादृश श्रोतुमपि मधुरम् आसीत्, अर्थमपि किञ्चिदपि अनर्थमपि नासीत्। यद् वक्तव्यं तद् तत्र सन्दिग्धं विना अत्यन्त स्पष्टतया उक्तवान्। एतेन रामः अत्यन्त सन्तुष्टः। अनन्तरं रामस्य गुणः अपि अत्र श्लाघनीयः, यतः गुणी च गुणरागी च विरलः सरलो जनः इति अस्ति। यदा अन्यः उत्तमं वदति तस्य श्लाघनीयगुणः अपि अपेक्षितः। अतः विद्वान् एव विजानाति इति अस्ति खलु। अतः रामस्यापि सः अपि स्मितपूर्वाभिभाषी। तस्य अपि वाल्मीकिः अत्यन्त रमणीयतया रामस्य गुणानां विषये कथयति। तादृशः रामः, सः स्वयमेव अत्यन्त मृदुभाषी, स्मितपूर्वाभिभाषी। वायुपुत्रस्य हनुमतः वचनैः सः अत्यन्त
आनन्दितः आनन्दित हृदयवान् हे राम जय जय प्रभञ्जन तनय भावुक भाषित रञ्जित हृदय राम जय जय victory to you O Lord Rama. Only one line I have given here, so later you have to apply this line to every line. Victory to you O Lord Rama अथवा संस्कृत भाषया प्रभञ्जन तनय भावुक भाषित रञ्जित हृदय श्रीराम जय जय. अग्रिम चूर्णिका तरणिसुत शरणागति परतन्त्रीकृत स्वातन्त्र्य. तरणिसुत शरणागति परतन्त्रीकृत स्वातन्त्र्य. तरणिसुतः कः? तरणिः इत्युक्ते सूर्यस्य नाम. सूर्यस्य 37 नामानि सन्ति अमरकोशे. द्युमणिस्तरणिः तथा तत्र भवति. तरणिः तरणिसुतः सूर्यपुत्रस्य सुग्रीवस्य शरणागति शरणागत्या अथवा शरणवर्णेन परतन्त्रीकृत स्वस्वातन्त्र्यं यः स्वस्वातन्त्र्यं विमुक्तवान् अथवा परायत्तीकृत्य स्वतन्त्रभावः यस्य स्वातन्त्र्यं सुग्रीवस्य अधीनम् अभवत् इति. तरणिसुत शरणागति परतन्त्रीकृत स्वातन्त्र्य. पुनरेकवारं वदामि. तरणिसुतः इत्युक्ते सुग्रीवः. तरणिसुतस्य सुग्रीवस्य शरणागत्या शरणवर्णेन परतन्त्रीकृत स्वातन्त्र्य परायत्तीकृत स्वतंत्र भाव हे राम जय जय. You gave up your freedom and authority for the friendship and help of Sugriva, the son of sun god. अत्र किं करोति एषः? सुग्रीवस्य मेलनम् अभवत्. अनन्तरं सुग्रीव समीपं हनुमान् किं करोति? स्वस्य भुजयोः राम लक्ष्मणौ उपाविश्य सुग्रीवस्य समीपम् आगच्छति. अनन्तरं प्रथममेव तेषाम् आगमनस्य उद्देशं कथयति. यतः सुग्रीवः अत्यन्तं भीतः आसीत्. रामस्य मनसि अपि कबन्धः उक्तवान् सुग्रीव सख्यं कुरु इति. अतः अत्र आगतवान्. अनन्तरं सुग्रीवः अपि रामस्य सह अपि समानव्यसनिनौ तस्य पत्नीं वालिः अत्यन्त बलात्कारेण तां स्वसमीपे तस्याः वासः तत्रैव आसीत्. अनन्तरं भ्रातरम् अपि राज्यात् निष्कासितवान्, बहिः प्रेषितवान् आसीत्. अत्यन्त दुःखितः सुग्रीवः. अनन्तरं सः निरपराधी, तथापि तस्य स्वस्य निरपराधविषये भ्रातरं वक्तुं बहुधा प्रयत्नं करोति. किन्तु एषः अत्यन्त प्रथमम् अत्यन्त क्रोधाविष्टः. भ्रातुः वचनं सर्वथा श्रोतुं सः न सिद्धः अस्ति. तस्य वधः कर्तुम् एव गच्छति, वधं कर्तुं गच्छति. अतः इदानीं सः मतङ्गाश्रमे अस्ति. इदानीं रामलक्ष्मणयोः दर्शनेन सः अपि अत्यन्तं उदितः. सः अपि बाहु प्रसारितवान् सख्यभावं प्रदर्श्य. अनन्तरम् अग्निं साक्षीकृत्य रामसुग्रीवौ तत्र मित्रत्वम् रामसुग्रीवयोः मित्रता जाता. उभावपि स्वस्ववृत्तान्तं कथयतः. एषः किं रामः एवं तरणिसुतं सुग्रीवं स्ववयस्येन परिगण्य स्वस्य स्वातन्त्र्यम् इत्युक्ते सः इदानीं शरणागतः. सः अपि सुग्रीवः सः यदिच्छति तत् कर्तुम् एषः सिद्धः जातः. तरणिसुत शरणागति सुग्रीवस्य शरणागत्या परतन्त्रीकृत स्वातन्त्र्य. स्वस्य पूर्वं
किम् आसीत्, अनन्यशासनीया इति आसीत्। तत्र भरद्वाजशासन, तत्र चित्रकूट गिरिकटकतटरम्यावसता अनन्यशासनीया इति। अत्र मैत्री भावनया स्वस्वातन्त्र्यमेव तस्य अधीनं कृतवान्, सुग्रीवस्य अधीनं कृतवान् इति अत्र अस्ति। तरणीसुत शरणागति परतन्त्रीकृत स्वातन्त्र्य। अस्तु, इदानीं सुग्रीवः रामस्य परममित्रम्। सः किम् इच्छति? वालिवधम् इच्छति। स्वस्य कथां सर्वं निवेदयति। रामः अपि सीता विषये पूर्वम् अयोध्यां त्यक्त्वा अरण्यवासः तत्सर्वं वदति। राक्षसानां हननम्, अनन्तरं रावणेन सीतापहरणं सर्वं सः अपि कथयति। सुग्रीवः अपि स्वस्य भ्रात्रोः वालिनः कथां कथयति। किमर्थं तस्य एतादृशी दशा प्राप्ता इति वदति। तत्सर्वं श्रुत्वा इदानीं तस्य अत्यन्त आप्तमित्रं रामः, सः किं करोति? तव भार्यापहारिणं तं वालिनम् अद्यैव हनिष्यामि इति एतस्य मित्रस्य साहाय्यं कर्तुं सः शपथं करोति। तदा सुग्रीवः वदति, सः सामान्यः न, मम भ्राता वालिः अत्यन्त पराक्रमी, तस्य पराक्रमं वदति। अनन्तरं परीक्षाद्वयं सः रामस्य भुजबलपराक्रमं, बाणकौशलम्, अस्त्रप्रयोगकौशलं सर्वं ज्ञातुम् इच्छति। यद्यपि केवलं दर्शनेन अथवा रामलक्ष्मणयोः अरण्ये वृत्तान्तकथनेन विश्वासः अस्ति, तथापि वालिनः पराक्रमस्य वालिनः अभिमुखः एषः भवितुं शक्यते वा? वालिवधं कर्तुम् एषः पारयति वा इति एषः परीक्षां कर्तुम् इच्छति। अतः सः तत्परीक्षाद्वयं करोति। रामस्य परीक्षा उपायेन रामः कथं तस्य अपेक्षायाः द्विगुणम् अथवा शतगुणं स्वस्य पराक्रमं प्रदर्श्य मित्रस्य मनसि अत्यन्त विश्वासं सः उत्पादयति। दृढघटित कैलासकोटि विकटदुन्दुभि कंकालकूट दूरविक्षेपदक्ष दक्षिणेतर पादांगुष्ठधर चलन विश्वस्त सुहृदाशया। पुनरेकवारं वदामि, भवन्तः पठनसमये अर्थानुगुणं पदानां योजनं कुर्वन्ति चेत् अनन्तरं कण्ठपाठः तु दृढघटित कैलासकोटि तथा भवति। अनन्तरं यदा कदाचित् अभ्यासं नास्ति अथवा इदानीं वयं बाल्ये यथा कण्ठपाठं कृतवन्तः तथा सुलभं नास्ति। इदानीं पुनः पुनः अभ्यासः करणीयः। अतः प्रथमम् अर्थं विना कण्ठपाठं कर्तुं शक्यते। अनन्तरम् अर्थावगमनेन ओहो एवं कथायाः स्वरूपम् एवम् अस्ति इति स्मृत्वा यदि एकं पदं वा तत्र मध्ये त्यक्तं भवति तदपि योजयितुं शक्यते। दृढघटित कैलासकोटि विकटदुन्दुभि कंकालकूट. That much, it is one line which talks about the skeleton of the Rakshasa Dundubi and how it was. Dridaghatita, it was well knit, that means they were all well connected, well united. कैलासकोटि कथमासीत्? कैलासशिखरवत् आसीत्। अनन्तरं किं कंकालकूट, कंकाल इस् अस्ति तस्य अस्थिराशिः, स्केलिटन्। कस्य? दुन्दुबेः। दुन्दुबि नाम विकटदुन्दुबि। So Dundubi's adjective is Vikata. So he was very cruel and very ferocious. Kankalakuta is his
the skeleton, the skeleton of this fierce Dundubi. Roughly I will explain and then प्रतिपदस्य अर्थं पुनरेकवारं वदामि यतः चूर्णिका यदा दीर्घा भवति पुनः पुनः अर्थकथनेन अत्यन्तस्पष्टं भवति। एतद् रामः किं कृतवान् दूरविक्षेप अत्यन्तदूरं विक्षिप्तवान्। कथं दूरविक्षेपदक्षः रामः कथं कृतवान् सः दक्षिणेतर पादांगुष्ठधरचलन दर very slight movement of dakshinetara. See, dakshina is right, dakshinetara, this is a beauty in Sanskrit. Instead of telling right, sorry, kshamyatam, dakshinetara is left, dakshina is right, dakshinetara, dakshina itara, other than right is the meaning. So it with left foot, toe, angushta, padangushta, darachalana. He did not do any great this thing, circus to throw this Kankala Kuta, which was like Kailasa Koti. There are very little slight movement of his left foot toe. He threw it, Dura Vikshepa. If Vali had thrown it to one yojana, he threw it to Shata yojana. And Vishwasta Suhrudashaya. By doing so, he brought lot of faith or trust in himself for Sugriva. That means Sugriva wanted to test Rama. So you proved, O Rama, you proved your prowess to Sugriva by flicking the mountain-like monstrous skeleton of Dundubi for a very long distance with your left toe, by just a slight movement of your left toe. यदा संस्कृतेन एव अर्थः अवगम्यते तदा आङ्ग्लभाषायाः साहाय्यमपि न अपेक्षते. इतोपि दर is very small, like pulsating, very small movement. इदानीं प्रतिपदार्थं वदामि. दृढ इत्युक्ते सुदृढं, घटित इत्युक्ते सहित, अत्यन्त सुदृढं सुदृढेन सहितं, कैलासकोटि इत्युक्ते तस्य शृङ्ग शिखर, कैलासशृङ्ग एव इत्युक्ते दुन्दुभिः महाकायः भीमकायः यथा सः तथा आसीत् भीमकायः, तस्य अस्थिपञ्जरमपि तथैव बृहदाकारम् अत्यन्त पर्वतोपमम् अस्ति. कैलासकोटि, कैलासस्य शृङ्गाणि इव, विकट दुन्दुभेः, विकट इति तस्य अत्यन्त तस्य देहस्य वैशाल्यमपि वर्णयति, तस्य स्वभावमपि वर्णयति. सामान्यकायः न, विकटकायः विशालकायस्य दुन्दुभिः तन्नाम सः तन्नाम राक्षसस्य कंकालकूटं शरीरस्य अस्थिराशेः दूरविक्षेपेण अथवा दशयोजन दूरं तद् क्षेपणं कृत्वा, क्षेपणे दक्षः समर्थः दक्षिणेतर पादांगुष्ठ. कथं कृतवान् सः? दक्षिणेतर पादांगुष्ठेन इत्युक्ते सव्यचरणाङ्गुष्ठस्य दरचलन, केवलं स्पन्दनम् अत्यन्त सूक्ष्मचलनेन विश्वस्त सुहृत् आशया, विश्वासम् उत्पादितवान्. कस्य मनसि? मित्रस्य, सुहृदः सुग्रीवस्य आशया, सुग्रीवस्य हृदयं यः विश्वासेन पूरितवान्, तादृश राम जय जय. आवश्यकं वा पुनरेकवारं वदामि. दृढघटित अत्यन्त सुदृढं परस्पर
योजित कैलासकोटि कैलासशिखरवत् उन्नत विकटदुन्दुभि कंकालकूट अत्यंत बृहत्कायस्य दुन्दुभेः अस्थिराशेः दक्षिणेतरपादाङ्गुष्ठधरचलनेन सव्यपादस्य अंगुष्ठस्य स्वल्पमात्रचलनेन दूरविक्षेपदक्ष अत्यंत दूरं किम् उक्तवती दशयोजनम् इति वा दशयोजनदूरं यः क्षिप्तवान् दशयोजनदूरे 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 तत् क्षेप्तुं समर्थवान् तादृशरा कृत्वा तत् कार्यं कृत्वा विश्वस्त सुहृदाशय विश्वस्त इत्युक्ते वेरी he got trusted so suhridasha sugriva was very much satisfied by this deed of Rama. That means here it's an adjective to Rama who O Rama who did this and whose friend was completely convinced to that Rama Jaya Jaya. That is how you have to take. You can even take this Dura Vikshepadaksha later. Dridaghatita Kailasa Koti Vikata Dundubi Kankala Kuta Dakshinetara Padangushta Darachalanena Dura Vikshepadaksha Vishwasta Suhridashaya Rama Jaya Jaya. अग्रिमान्यदेका अन्यद् चूर्णिकाद्वयम् अस्ति अत्र किष्किन्धाकाण्डे तदा अनन्तरं पश्यामः प्रश्नाः अथवा सव्यहस्त इत्युक्ते वामहस्त दक्षिण इज राइट सव्य अर्जुन was called as सव्य साचिन सव्य and ambidextrous who can shoot arrows by left hand as well as right hand. Savya is this. Usually in some stotras you get this. Eshaha dakshinaha, eshaha vamaha. Savya hasta ityukte left hand. Copy. Purvatana, somebody has asked the meanings of the previous lessons. Prithvi Mahodaya, Prithvi Shanai. YouTube मध्ये एतत् सर्वं लभ्यते अतः व्योमपाठशाला रघुवीरगद्यम् इति दीयते चेत् सर्वं पूर्वतनपाठाः तत्र अपलोड् कृताः तत् शृणोतु इदानीं प्रतिदिनं कक्षाद्वयं वा कक्षात्रयं करोतु किं 43rd चूर्णिका अत्र किं what is your doubt? There is no धातु परतन्त्रीकृतः इति तदेव तरणिसुत शरणागति परतन्त्रीकृतः तप्रत्ययः रामः तादृशः स्वातन्त्र्यं यः परतन्त्रीकृतः जय जय इति हृदय कलुष इत्युक्ते कलुष कालुष्यम् इत्युक्ते इम्प्यूरिटीस् हृदय कलुष इत्युक्ते when our mind is full of bad thoughts, mind or heart, whether both are interconnected. So this Shabari was so pure at heart. How did she attain that state? She had served so many rishis and she had all her whatever impurities in her heart she had and everything. She was now nirmala, nishkalushya, all these are synonyms. So hridaya kalusha is that impurities in the heart, who had not even a trace of impurity in her heart.
वाल्मीकि रामायणे वा दक्षिणेतरपादाङ्गुष्ठ इति नास्ति, किञ्चित् अत्र तेन किं कर्तुम् इच्छति एषः रामस्य एतत् अत्यन्तलीलया एतत् कार्यं कृतवान् इति वक्तुं वामपादस्य वामहस्तस्य यदा उपयोगः सामान्यतः रूढौ प्रयोगः अस्ति तथा तत्र यदस्ति साक्षात् एवम् अत्र नास्ति कदाचित् अधिकमपि अस्ति कदाचित् तद्दिने उक्तवती सीतापहरण प्रसङ्गः नास्ति सीता स्वयंवरः नास्ति तथा each poet after Valmiki, for them Ramayana and Mahabharata is the source for all their works, whether it is Kalidasa or Bhasa. So many poets have rewritten Ramayana. They have not changed the Moola Katha. Here and there, they have used their own imagination. They have made it more beautiful sometimes, more beautiful in the sense what Valmiki has not elaborated. That part has been taken and that has been elaborated, and that for readers that definitely gives lot of enjoyment. So rasaswadaha kartum shakyate. तस्य अर्थः मूलकथायाः परिवर्तनं केनापि न कृतम् मूलकथा भङ्गः यथा न भवेत् तथा केषाञ्चन प्रसङ्गानाम् अधिकवर्णनम् are the words they use just as I told Bhoja's word using there Valmiki doesn't tell that Dashamukha's Kirti Mandala started declining or it's losing its luster. These are all the poet's imagination. So there is no harm in doing this. So the अस्माभिः अपि तस्य आस्वादनं कर्तुं शक्यते अस्तु अत्र स्थगयामः कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः धन्यवादाः शुभरात्रिः परश्वः पुनर्मिलामः।